वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं ब्रूमः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। सम्प्रति महाभाष्यस्य नवाह्निकस्य प्रथमाह्निके व्याकरणपदार्थः इति पाठः प्रचलति। अस्य पाठस्य मुख्यांशाः भवन्ति सूत्रं व्याकरणम् इति निरूपणम्। सूत्रं व्याकरणम् इत्युक्ते आक्षेपः। अतः शब्दः व्याकरणम् इति प्रतिपादनम्। शब्दः व्याकरणम् इत्युक्ते तत्र दोषः। लक्ष्यलक्षणे व्याकरणम् इति मतप्रदर्शनम्। आक्षेपनिराकरणपूर्वकं पुनः सूत्रं व्याकरणम् इति व्यवस्था। इत्येवमाद्याः अत्र मुख्यांशाः भवन्ति। यद्यपि बहुनाधीशे तथापि पठपुत्रव्याकरणम् अत्र व्याकरणशब्दः श्रूयते। कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः व्याकरणशब्दः श्रूयते। तेषां हि सामर्ग्यजुषां पवित्रं महर्षयो व्याकरणं निराहुः। प्रधानञ्च षट्स्वङ्गेषु व्याकरणम् तस्मादध्येयं व्याकरणम्। प्रथमे हि विद्वांसो वैयाकरणाः सर्वशास्त्रमूलत्वाद् व्याकरणस्य। इत्येवमादिषु श्लोकेषु वा वचनेषु वा बहुत्र व्याकरणम् इति पदं श्रूयते। एवं श्रूयमाणस्य व्याकरणशब्दस्य कः अर्थः इति विचारयितुं वयं प्रवृत्ताः। ततः पूर्वं नाम व्याकरणशब्दार्थः कः इति विचारात् प्राक् व्याकरणशब्दः कथं निष्पन्नः इति किञ्चित् आलोचयामः। व्याक्रियन्ते असाधुशब्देभ्यः पृथक्कृत्य साधुशब्दाः प्रतिपाद्यन्ते अनेन इत्यर्थे वि आङ् इत्युपसर्गद्वयपूर्वकात् डुकुरीकरणे इत्यस्मात् धातोः अनुबन्धलोपे कुरु मात्रं तिष्ठति। तदानीं करणाधिकरणयोश्च इति सूत्रेण करणे अर्थे ल्युट् प्रत्ययः विधीयते। ल्युट् प्रत्यये लकारडकारयोः अनुबन्धलोपः। कुरु यु इति स्थिते युवो नाम वि आ कृ यु। वि आ इत्यत्र इकोणसूत्रेणादेशे सति नाम इकारस्य स्थाने यकारे सति व्याकृ यु इति स्थिते युवोरनाकौ इति सूत्रेण यु इत्यस्य स्थाने अन आदेशे व्याकृ अन सार्वधातुकार्धधातुकयोः इति सूत्रेण कृ इत्यत्र ऋकारस्य स्थाने गुणे अकारे उरन् रपरः इति सूत्रेण तस्य रपरत्वे च व्याकरण इति शब्दः निष्पद्यते। ततः सुप्रत्यये नपुंसकलिङ्गे प्रथमभक्तेकवचने अतोमिति सूत्रेण अम् आदेशे अमिपूर्वः इति सूत्रेण पूर्वरूपे च कृते व्याकरणम् इति शब्दः निष्पद्यते। इत्थं निष्पन्नेन व्याकरणशब्देन कस्य अर्थस्य ग्रहणम्
इति प्रश्नः कृतः भाष्ये। अथ व्याकरणमित्यस्य शब्दस्य कः पदार्थः इति। नाम व्याकरणे प्रधानांशाः भवन्ति सूत्रं, वार्तिकम्, उदाहरणं, व्याख्यानम् इत्यादीनि। अत्र व्याकरणपदबोध्यः अर्थः सूत्रं वा वार्तिकं वा उदाहरणं वा व्याख्यानं वा इत्येनम् आशयं मनसि निधाय पृष्टम् अथ व्याकरणमित्यस्य शब्दस्य कः पदार्थः। तदानीं भाष्यकृता समाहितं सूत्रम् इति। नाम अष्टाध्याय्यां वृद्धिरादैच् इति सूत्रादारभ्य अन्त्यं सूत्रम् अ इति यद्वर्तते तावत्पर्यन्तं पठितानां सूत्राणां व्याकरणम् इति व्यवहारः इत्यर्थः। नाम अष्टाध्याय्यां यावन्ति सूत्राणि सन्ति तेषां सर्वेषां सूत्राणां व्याकरणम् इति व्यवहारः इति तदर्थः। तदुपरि आक्षेपः प्रदर्शितः यथा व्याकरणं नाम सूत्रम् इति उच्यते चेत् तर्हि दोषः। कः दोषः चेत् सूत्रे व्याकरणे षष्ठ्यर्थोऽनुपपन्नः इति। अयमाशयः षष्ठीशेषे इति सूत्रेण सम्बन्धे अर्थे षष्ठी विभक्तिः विधीयते। तत्र सूत्रे षष्ठीशेषे इति सूत्रे उक्तं शेषे षष्ठी। शेषो नाम कारकप्रातिपदिकार्थव्यतिरिक्तः सम्बन्धरूपो अर्थः शेषः। तस्मिन् अर्थे षष्ठी विभक्तिः। इयं षष्ठी विभक्तिः नाम अनेन सूत्रेण विधीयमाना षष्ठी विभक्तिः किं निमित्तमाश्रित्य प्रवर्तते इत्युक्ते भेदसम्बन्धनियामिका इत्युक्तम्। यत्र उभयोः भेदः प्रतीयते तत्रैव इयं षष्ठी। यत्र कुत्रापि भवतु षष्ठीशेषे इति सूत्रेण षष्ठी विभक्तिः प्रवृत्ता इत्युक्ते अवश्यं तत्र द्वौ अंशौ भिन्नौ भवतश्चेत् तदानीमेव। यथा राज्ञः पुरुषः, राजा अन्यः, पुरुषोऽपि अन्यः। भिन्नयोः अनयोः यः सम्बन्धः भवति तस्य सम्बन्धस्य नियामिका इयं षष्ठी विभक्तिः। यथा राजा नाम स्वामी भवति, पुरुषः स्वपदार्थः भवति नाम सेवकः भवति। तथा च अनयोर्द्वयोः सम्बन्धः नाम स्वस्वामिभावसम्बन्धः इत्युच्यते। सः सम्बन्धः अत्र षष्ठ्या बोध्यते। व्याकरणस्य सूत्रम् इति व्यवहारः सार्वजनीनः अस्ति। नाम सर्वैः जनैः एवं लोके व्यवह्रियते। व्याकरणस्य सूत्रमिदं यथा इको यणचि इति सूत्रं वर्तते। कुत्रत्यमिदं सूत्रम् इत्युक्ते भोः व्याकरणस्य सूत्रमिदम् इति। अतः प्रयोगं पश्यामः सुष्ठु। प्रयोगः कथमस्ति? व्याकरणस्य सूत्रम्। यदि सूत्रमेव व्याकरणं तर्हि तयोरभेदात् भेदनिमित्तिका षष्ठी न स्यात्। पूर्वं किमुक्तं? किं नाम व्याकरणम् इत्युक्ते सूत्रम् इत्युक्तं। नाम अष्टाध्याय्यां वृद्धिरादैः सूत्रादारभ्य अन्तिमं सूत्रम् अ इति यद्वर्तते
तावत्पर्यन्तं यानि यानि सूत्राणि पठितानि तेषां सर्वेषां मिलित्वा व्याकरणम् इति व्यवहारः भवतु अङ्गीकुर्मः किन्तु व्याकरणस्य सूत्रम् इको यणचि इत्यादिकम् इति व्यवहारः अस्ति एतावता षष्ठी विभक्तिः कदा प्रवर्तते इत्युक्ते यत्र उभयोर्भेदः यथा राजा अन्यः पुरुषः अन्यः सीतायाः पतिः सीता अन्या पतिरन्यः गुरोः शिष्यः गुरुः अन्यः शिष्यः अन्यः इत्येवं रीत्या यत्र उभयोः भेदः भवति तस्य भेदस्य प्रतिपादनार्थमेव षष्ठी विभक्तिः प्रवर्तते इदानीं किं नाम व्याकरणम् इत्युक्ते व्याकरणं नाम सूत्रम् इत्युक्ते यदि व्याकरणमेव सूत्रं पुनः तयोर्द्वयोः परस्परं भेदः नास्ति एव यदा भेदः नास्ति तर्हि भेदनिमित्तिका षष्ठी नास्त्येव न स्यादेव किन्तु लोके प्रयोगः अस्ति व्याकरणस्य सूत्रम् इति अतः व्याकरणस्य सूत्रम् इति प्रयोगानुसारेण व्याकरणं नाम सूत्रम् इत्यर्थः वक्तुं न शक्यते एव किञ्च सूत्रं नाम किम् इत्युक्ते व्याकरणम् इति भवता उक्तम् इदानीम् अथातो धर्मजिज्ञासा अथातो ब्रह्मजिज्ञासा इत्येवं रीत्या अथातो धर्मजिज्ञासा इति पूर्वमीमांसाशास्त्रस्थं सूत्रम् अथातो ब्रह्मजिज्ञासा इति वेदान्तशास्त्रस्थं सूत्रम् भवता किमुक्तं सूत्रं नाम व्याकरणम् इत्युक्ते अथातो धर्मजिज्ञासा अथातो ब्रह्मजिज्ञासा इत्येवं वेदान्तादिशास्त्रेषु सूत्रत्वेन व्यवहारः अस्ति सः व्यवहारः वेदान्तादिषु न स्यात् कुतः इत्युक्ते सूत्र व्याकरणं नाम सूत्रम् इति भवता उक्तं तर्हि सर्वत्रापि सूत्रम् इत्युक्ते व्याकरणे यदस्ति तदेव न इको यणचि इत्यादिकं वृद्धिरादैः इत्यादिकं तदेव सूत्रत्वेन व्यवह्रियेत न तु वेदान्तादिशास्त्रस्थं सूत्रत्वेन व्यवहर्तुं न शक्यते अपि च अन्योपि दोषः सूत्रशब्देन सम्पूर्णायाः अष्टाध्याय्याः एव ग्रहणं स्यात् किं नाम व्याकरणमित्युक्ते सूत्रमित्युक्तं नाम अष्टाध्याय्यां यावन्ति सूत्राणि सन्ति सर्वेषां सूत्राणां मिलित्वा आहत्य व्याकरणे व्यवहारः अस्ति चेत् केवलं वृद्धिरादैच् इत्येकं सूत्रम् अदेङ्गुणः इत्यपरं सूत्रम् एवं यत्र कुत्र एकैकं सूत्रं यद्वर्तते तस्य सूत्रत्वेन ग्रहणं न स्यात् कुतः इत्युक्ते सम्पूर्ण अष्टाध्याय्याः एव व्याकरणत्वेन व्यवहारः सूत्रत्वेन व्यवहारः स्यात् एकैकस्य वृद्धिरादैच् अदेङ्गुणः इकोणुर् इत्यादीनां तु न स्यात् तेषां कथं व्यवहारः इत्युक्ते वृद्धिरादैच् इति योगः अदेङ्गुणः इति योगः इति योगत्वेनैव तेषां व्यवहारः स्यात् न तु सूत्रत्वेन यथा योगे योगे उपतिष्ठते इति भाष्यकारेण प्रयोगः अतः व्याकरणं नाम सूत्रम् इत्यर्थः नैव वक्तुं शक्यते एतावत् किं जातं व्याकरणं नाम सूत्रमित्युक्ते षष्ठ्यर्थो नोपपद्यते इत्येकः दोषः वेदान्तादिशास्त्रसम्बद्धानि यानि सूत्राणि तेषां सूत्रत्वेन व्यवहारो न स्यात् इत्यपरो दोषः व्याकरणशास्त्रेपि वृद्धिरादैच् इति एकैकस्यापि सूत्रस्य व्याकरणसूत्रव्यवहारः न स्यात् इत्यपरः अपि दोषः किञ्च अन्योपि दोषः व्याकरण नाम सूत्रमित्युक्ते अन्योपि दोषः यथा शब्दाप्रतिपत्तिः इति प्रतिपत्तिः नाम बोधः इत्यर्थः प्रति उपसर्गपूर्वकात् पदगतौ इत्यस्मात् धातोः स्त्रियां क्तिन् यत् सूत्रेण क्तिन् प्रत्यये सति प्रतिपत्तिः इति शब्दः निष्पद्यते बोधः इत्यर्थः न
प्रतिपत्तिः अप्रतिपत्तिः नाम बोधाभावः शब्दानाम् अप्रतिपत्तिः शब्दाप्रतिपत्तिः कर्मणि षष्ठी नैतत्पुरुष गर्भित षष्ठी तत्पुरुष समासः शब्दकर्मक प्रतिपत्त्यभावः शब्दाप्रतिपत्तिः इत्युक्ते शब्दकर्मक प्रतिपत्त्यभावः न कोऽर्थः इति चेत् लोके शब्दानां ज्ञानं कथं भवति इति चेत् व्याकरणात् शब्दान् प्रतिपद्यामहे इति व्यवहारः अस्ति शब्दान् कथं प्रतिपद्यामहे इत्युक्ते व्याकरणात् इति व्याकरणं नाम किम् इत्युक्ते एतावत्पर्यन्तं सूत्रम् इत्युक्तं किन्तु शब्दानां ज्ञानं न केवलं सूत्रादेव भवति किन्तु व्याख्यानतोऽपि भवति अतः व्याकरणं नाम सूत्रम् इत्यर्थः नैव वक्तुं शक्यते इत्यपरो दोषः तदुपरि आक्षेपः क्रियते भोः व्याख्यानम् इति पृथक् कुत्रापि न भवति ननु च तदेव सूत्रं विगृहीतं व्याख्यानं भवति नाम व्याख्यानं नाम सूत्रस्यैव विशेषेण विवरणम् अतः व्याकरणं नाम सूत्रम् इत्यर्थाभ्युपगमे न कापि विप्रतिपत्तिः इति प्रष्टा शङ्कते इतरे दोषाः सन्तु तेषां दोषाणां समाधानं पश्यामः किन्तु व्याकरणम् इत्युक्ते सूत्रम् इत्यर्थस्वीकारे न केवलं व्याकरणात् शब्दान् प्रतिपद्यामहे इत्युक्ते न केवलं सूत्रादेव किन्तु व्याख्यानादपि इत्युक्ते तद्व्याख्यानं सूत्रादेव लभ्यते इति चेत् भोः न केवलं चर्चापदानि व्याख्यानं वृद्धिः आत् ऐच् इति भोः भवान् किं चिन्तयति वृद्धिः आत् ऐच् इति यानि त्रीणि पदानि सन्ति तदेव व्याख्यानमिति न किं तर्हि उदाहरणं प्रत्युदाहरणं वाक्याध्याहारः इत्येतत् समुदितं मिलित्वा व्याख्यानं भवति चर्चापदानि नाम चर्च्यमानानि पदानि अर्थात् विभज्यमानानि पदानि यथा वृद्धिः आत् ऐच् इति पदविभागः त्रिपदं सूत्रम् इत्येव न व्याख्यानं किं तर्हि वाक्याध्याहारः इत्युक्ते वाक्यघटकानां पदानां सूत्रान्तरे श्रुतानाम् अध्याहारः यथा हल्ङ्याभ्यो दीर्घात् सुदिस्य पृक्तं हल् इति सूत्रं तत्र समन्वयं कुर्मः आदौ पदविभागः हल्ङ्याभ्यः दीर्घात् सुतिसि अपृक्तं हल् इति पदविभागः अनन्तरं समासः हल् च ङी च आप् च हल्ङ्यापः तेभ्यः हल्ङ्याभ्यः द्वन्द्वसमासः सु च ति च सि च एतेषां समाहारः सुतिसि इत्येवं विग्रहवाक्यप्रदर्शनम् अनन्तरं हल्ङ्याभ्यः इत्यत्र ङी इति शब्देन ङीप् प्रत्ययस्य ङीषु प्रत्ययस्य ङीन् प्रत्ययस्य च इति त्रयाणां ग्रहणम् एवम् आप् शब्देन टाप् डाप् चाप् इति त्रयाणां ग्रहणम् अनन्तरं हल्ङ्याभ्यः इति पञ्चम्यन्तं वर्तते तेन तस्मादित्युत्तरस्य इति परिभाषया उत्तरस्य इत्यर्थः लभ्यते किन्तु उत्तरस्य नाम परस्य इत्यर्थः तत्
अपृक्तन्नाम अपृक्त एकाल प्रत्ययः इति सूत्रेण विहिता संज्ञा विशेषः। एकाल प्रत्ययः यः सः अपृक्तः इति। लोपः इति पदस्य अत्र अनुवृत्तिः हल्पदेन सामानाधिकरण्यात् कर्मसाधनत्वं लुप्यते इत्यर्थलाभ। यद्यपि लोपः इति पदस्य अत्र अनुवृत्तिः वर्तते, किन्तु हल् पदं प्रथमविभक्त्यन्तं वर्तते। हल् लोपः इत्युक्ते अर्थः न घटेत इति हेतोः लोपः इत्यस्य लुप्यते इत्यर्थः। इत्येवं रीत्या एतेषां सर्वेषां पदानां स्वीकारे एतेषु पदेषु नाम सूत्रे पदविभागः, समासः, विग्रहवाक्यम्, अनुवृत्तिः इत्येतत् सर्वं मिलित्वा सूत्रार्थः तत्र सिद्ध्यति। हलन्तात् परं दीर्घो यो ज्ञापौ तदन्ताच्च परं सु ति सि इत्येतत् अपृक्तं हल् लुप्यते इति सम्पूर्णः सूत्रार्थः आयाति। उदाहरणं राजा, रमा, गौरी। अत्र राजन् शब्दः हलन्तः, तस्मात् परः यः सु प्रथमविभक्ति एकवचने सु तस्य सुप्रत्ययस्य अनेन सूत्रेण लोपो भवति। एतावत् हलन्तनिमित्तकोऽयं सुलोपः। रमा सु इति स्थिते आबन्तिनिमित्तकोऽयं सुलोपः अनेन सूत्रेण। एवं गौरी शब्दात् सुप्रत्यये ञन्तनिमित्तकः अयं सुलोपः भवति। अत्र इदानीं दलसार्थक्यं हल्ङ्याभ्यः इति कथनेन ग्रामणीः इत्यत्र सुलोपो न। नाम ग्रामं नयति इत्यस्मिन् अर्थे ग्राम इत्युपपदपूर्वकात् नी धातोः क्विप् प्रत्यये अग्रग्रामाभ्यां नैतेर्णो वक्तव्यः इति ग्रामणी इत्यत्र सुप्रत्ययः क्रियते। यद्यपि ग्रामणी इत्यत्र दीर्घः अस्ति, तावता दीर्घात् परः अयं सु इति हेतोः लोपः नायाति। कुतः? दीर्घः अस्ति, किन्तु इदं ग्रामणी इति प्रातिपदिकं न हलन्तं न ञन्तं नापि आबन्तमिति हेतोः अत्र सुलोपो न इति। एवं दीर्घात् इत्युक्ते निष्कौशाम्बिः, कौशाम्ब्याः निष्करान्तः इत्यस्मिन् अर्थे निष्कौशाम्बी इत्यत्र यः ङी वर्तते तस्य स्थाने ह्रस्वः जातः। गोस्त्रियोरुपसर्जनस्य इति ह्रस्वे स्थानिवद्भावेन तत्र ङन्तस्य सत्वे ङन्तत्वस्य सत्वेपि दीर्घस्य अभावात् तत्र सुप्रत्ययस्य लोपः न। एवं सुतिसि इत्युक्ते अभैत्सीत् इत्यत्र च्लेः सिचः न लोपः। कुतः इत्युक्ते भिद् धातुः लुङ् लकारे चिलि विकरणे च्लेः स्थाने सिज् विधीयते। वदौर्धहलन्तस्य सूत्रेण धातोः इकारस्य ऊर्ध्व ऐकारः खर्जीय सूत्रेण चर्त्वे अभैत् स ईत् अस्तिशोपृक्सूत्र ईडागमः अभैत् स ईद् इत्यत्र यद्यपि सु वर्तते अभैत् इत्यत्र हलन्तं वर्तते। अनन्तरम् अयं सु कीदृश इत्युक्ते सिच् नाम सिरूपः अस्ति, किन्तु अस्य लोपः नास्ति। कुतः इत्युक्ते टिपासहचरितस्य सिपोग्रहणात् सिचोग्रहणं नास्ति इति कौमुदी। सुतिसि इत्यत्र तिशब्देन टिपः ग्रहणं, तत्साहचर्यात् मध्यमपुरुषे वचने यः सिप् भवति तस्यैव तत्र लोपः भवति, न तु सिचः इति। एवं अपृक्तम् इति कथनेन बिभर्ति इत्यत्र तिपः अपृक्तत्वाभावात् लोपो न। अन्यथा भ्री धातुः तत्र श्लुविकरणः भवति, जोहोत्यादिगणे अस्ति। अभ्यासकारे कृते यस्यति बिभेद् अ लिट्लकारे बिभेद भेद इति हलन्तः वर्तते, आ इति प्रत्ययः अस्ति, किन्तु अपृक्तः अयं प्रत्ययः नास्ति इति हेतोः नल् प्रत्ययस्य लोपो नास्ति। इत्येवं उदाहरणं प्रत्युदाहरणम् इत्यादिकं सर्वं मिलित्वा व्याख्यानं भवति। अतः सूत्रं व्याकरणमिति चेत्
षष्ठ्यर्थः नोपपद्यते शब्द प्रतिपत्तिश्च इत्येवं दोषद्वयमुक्तम्। एतावता सूत्रं व्याकरणम् इत्युक्ते दोषद्वयमागत हेतोः पक्षान्तरमुक्तं यथा एवं तर्हि शब्दः इति। व्याक्रियते असौ इति व्युत्पत्त्या शब्दः व्याकरणपदवाच्यः इति। एतावत्पर्यन्तं व्याक्रियते असौ इति निष्पत्त्या व्याकरणं सूत्रमित्युक्तम्। इदानीं सूत्रमित्युक्ते सति दोषः आगतः, अतः व्याकरणं नाम शब्दः इति वदामश्चेत् शब्दः नाम अष्टाध्याय्याः लक्ष्यं शुद्ध्युपास्यः इत्यादिकमेव व्याकरणम्। एवञ्च लक्ष्यलक्षणभावरूपसम्बन्धे अर्थे षष्ठीति व्याकरणस्य सूत्रम् इति घटते। एतावता इदानीं द्वितीयं मतमिदम् आदौ व्याकरणं नाम किमित्युक्ते सूत्रमित्युक्ते सति केचन दोषाः उक्ताः। भवतु तं पक्षं त्यक्त्वा व्याकरणं नाम शब्दः इत्यर्थं वदामः इति अस्य पक्षस्य सारः। तदुपरि उच्यते शब्दैरर्थः आक्षेपः। यदि व्याकरणं नाम शब्दः इत्युच्यते चेत् ल्युडर्थः नोपपद्यते। कः आशयः इति चेत् शब्दः लक्ष्यम् इदमेव व्याकरणमित्युक्ते करणार्थे ल्युट् प्रत्ययार्थः नोपपद्यते। कुतः पूर्वं किमुक्तं व्याक्रियन्ते शब्दाः अनेन इति व्याकरणमित्युक्ते सूत्रेण साधुशब्दाः व्याक्रियन्ते, अतः सूत्रं कदाचित् व्याकरणं स्यात्, किन्तु शब्देन शब्दाः न व्याक्रियन्ते। शब्दः व्याक्रियमाणत्वात् कर्मैव भवति न तु कारणम् इति ल्युट् प्रत्ययः करणार्थे उक्तः। व्याक्रियते असौ इति कर्मार्थः स्वीक्रियते शब्दः वक्तुं शक्यते। एतावता कारणं करणार्थे तु ल्युट् प्रत्ययः तत्र नोपपद्यते, किञ्च भवार्थे तद्धितप्रत्ययः नोपपद्यते। व्याकरणे भवः योगः वैयाकरणः, नाम व्याकरणशास्त्रे भवः यः योगः नाम सूत्रम्, तस्य वैयाकरणस्य व्यवहारः अस्ति। किन्तु व्याकरणे अर्थात् अष्टाध्याय्यां शब्दाः न सन्ति, किन्तु सूत्राणि इति हेतोः अयम् अपरः दोषः। शब्दः व्याकरणमित्यङ्गीकारे अन्यः दोषोऽपि प्रदर्शितः, यथा प्रोक्तादयश्च तद्धिताः इति। तेन प्रोक्तम् इत्यधिकारे अणादयः तद्धिताः प्रत्ययाः विहिताः, यथा आपिशलिना प्रोक्तं व्याकरणम् आपिशलम्, पाणिनिना प्रोक्तं पाणिनीयम्। आपिशलिना वा पाणिनिना वा शब्दाः न प्रोक्ताः, किन्तु सूत्राण्येव। व्याकरणपदार्थः सूत्रम् इति उच्यते चेत् भवार्थे प्रोक्तार्थे च तद्धितः, व्याकरणपदार्थः शब्दः इति उच्यते चेत् भवार्थे प्रोक्तार्थे च तद्धितः न स्यात् इति अपरः आक्षेपः। अत्र भाष्ये भवार्थे तद्धितः प्रोक्तादयस्य तद्धितः इति द्वयं किमर्थं भवे च तद्धितः इत्येवम् उच्यताम्। भवे च तद्धितः इत्युच्यते, प्रोक्तादयस्य तद्धिताः इति उभयं किमर्थं भवे च तद्धितः इति मास्तु। किं तर्हि प्रोक्तादयश्च तद्धिताः तावदेव उच्यताम्। आदिशब्देन नाम प्रोक्तादयश्च, अत्र आदिशब्देन भवार्थस्य ग्रहणं भवत्येव इति अवान्तरः प्रश्नः। अत्र भगवता भाष्यकृता समाधानमुक्तं पुरस्तात् इदम् आचार्येण दृष्टं भवे च तद्धितः इति तत् पठितं। नाम आदौ तेषां बुद्धौ भवार्थे तद्धितः बुद्धौ आगतः भवे च तद्धितः इत्युक्तं। ततः उत्तरकालमिदं दृष्टं बुद्धौ आगतं, ततः उक्तं प्रोक्तादयस्य तद्धिताः इत्यतः तदपि पठितं। न च इदानीम् आचार्याः सूत्राणि कृत्वा निवर्तयन्ति इति।
अत्र आचार्याः इत्युक्ते वार्तिककाराः इत्यर्थः। तेषां मुखारविन्दात् आदौ भवेत् तद्धिता इत्यागतम्। तदनु प्रोक्तादेश्च तद्धिताः इत्यप्यागतम्। आचार्याः सूत्राणि कृत्वा, अत्र सूत्रशब्देन वार्तिकस्य ग्रहणं, वार्तिकान् कृत्वा नाम उक्त्वा ततः न निवर्तयन्ति इत्यर्थः। कर्मधारय समास प्रकरणे विशेषणं विशेषेण बहुळम् इति पठितं। ततः सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः इत्यादीन्यपि सूत्राणि पठितानि। किन्तु इमानि सर्वाण्यपि सूत्राणि प्रपञ्चार्थानि। विशेषणं विशेषेण बहुळम् इति सूत्रेणैव सर्वेषां लक्ष्याणां सिद्धिर्भवति। सन्महत् परमोत्तमोत्कृष्टाः पूज्यमानैः इत्यादीनि सूत्राणि प्रपञ्चार्थानि इत्युक्तम्। एवम् अलुगुत्तरपदे इति सूत्रात् परं पठितानि प्रपञ्चार्थानि सूत्राणि। तथा प्रोक्तादयस्य तद्धिताः इत्यस्य प्रपञ्चार्थमिदं भवेत् तद्धितः इति अतः न दोषः। सत्यं भोः, अभिहितस्य पुनरभिधानं नाम पौनरुक्त्यं नाम कश्चन दोषः भवति किल इत्युक्ते, विजिगीषु कथायाम् अभिहितस्य पुनरभिधानं नाम अशक्तिसूचकं भवति। प्रकृते तु व्युत्पादनार्थत्वात् नाम छात्राणां कृते अत्र व्युत्पत्तिप्रदर्शनार्थम् इति हेतोः पुनः नाम उक्तस्य पुनः कथितेपि न दोषाय भवति। आचार्याः आत्मोक्तं न निवर्तयन्ति। पूर्वमुक्तम् अत्र सूत्रशब्देन वार्तिकानां ग्रहणमिति। व्युत्पादनाय व्याख्येये अर्थे तेषां तात्पर्यम्, अतः न दोषः। अयं तावत् अदोषः। अनन्तरं भवता उक्तं शब्दे ऋडर्थः, व्याकरणं नाम शब्दः इत्युक्ते ऋडर्थो नोपपद्यते इति। कुतः इत्युक्ते करणाधिकरणे सूत्रेण करणार्थे लिड्विहितः न तु अर्थान्तरे। तत्र उच्यते न अवश्यं करणाधिकरणयोरेव लिड्विधीयते। सत्यं भवता इदं सूत्रं ज्ञातं। करणाधिकरणयोश्च करणे अधिकरणे च अर्थे लिड्विधीयते। किन्तु अन्येष्वपि कारकेषु लिड् विधीयते। कथं? कृत्यल्युतो बहुलम् इति सूत्रमत्र प्रमाणम्। कृत्याः तव्यत्, तव्य, अनियर्, केलिमर्, ण्यत्, यत्, ख्यप् इति सप्तानां कृत् प्रत्ययानां कृत्यप्रत्ययत्वेन व्यवहारः अस्ति। तथा च कृत्यप्रत्ययाः यस्मिन् अर्थे विहिताः इत्युक्ते प्रायः स्थूलतः वयं वदामश्चेत् तयोरेव कृत्यक्तखलर्थाः इति सूत्रानुसारेण कर्मणि अर्थे भावे च अर्थे कृत्यप्रत्ययाः विहिताः। एवं ल्युट् प्रत्ययः कस्मिन् अर्थे विहितः इत्युक्ते पूर्वमुक्तया रीत्या करणाधिकरणे सूत्रानुसारेण करणे अधिकरणे च अर्थे विहितः। किन्तु एते प्रत्ययाः कृत्यप्रत्ययाः लिट् प्रत्ययाश्च बहुलं भवन्ति इत्युक्ते यस्मिन् अर्थे एते उक्ताः ततः अन्यस्मिन् अर्थेऽपि भवन्ति इत्यर्थः। तद्यथा प्रस्कन्दनं प्रपतनम् इति अत्र उदाहरणम्। तयोरेव कृत्यक्तकलर्थाः इति भावकर्मणोः कृत्यप्रत्ययः प्रोक्तः। इतः पूर्वमुक्तम्। कृत्यल्युतो बहुळम् इति सूत्रं किं करोति इत्युक्ते अन्यत्राप्यर्थे नाम यस्मिन् अर्थे ते प्रत्ययः ततः अन्यत्राप्यर्थे एते भवन्ति। यथा प्रपतनं, प्रपतन्ति अस्मात् इत्यस्मिन् अर्थे प्र उपसर्गपूर्वकात् पतल गतौ इति धातोः अपादाने अर्थे लिट् प्रत्ययः विधीयते। एवं प्रस्कन्दनम् एतावता किं जातं? कृत्यल्युतो बहुळमिति सूत्रानुसारेण लिट् प्रत्ययः करण
अधिकरणभिन्नार्थेऽपि भवति इति सिद्धं। प्रकृते व्याकरणम् इति शब्दे कर्मणि लिट् प्रत्ययः विधीयते। नाम व्याक्रियते असौ इति व्याकरणम् इति शब्दः इत्यर्थः। अतः शब्दे ऋडर्थो नोपपद्यते इत्याक्षेपस्य अत्र अवकाश एव नास्ति। अथवा अन्यदेव समाधानं शब्दैरपि शब्दाः व्याक्रियन्ते। यथा सूत्रैः शब्दाः व्याक्रियन्ते शब्दैरपि शब्दाः व्याक्रियन्ते तद्यथा गौः इत्युक्ते सर्वे सन्देहाः निवर्तन्ते न अश्वः न गर्दभः इति। अयमर्थः व्याकरणशब्दः करणलिडन्त एव भवतु अथापि न क्षतिः। शब्दैरपि शब्दाः कथं व्याक्रियन्ते इत्युक्ते व्याक्रियन्ते एव। यथा अयं गौः इति गां प्रदर्श्य इदमुक्तम्। उक्ते सति अयं गौः इति कथनेन अयं न अश्वः अयं न गर्दभः इत्येवं रीत्या अन्येषां शब्दानां निवृत्तिर्भवति। अतः शब्दे ऋडर्थो नोपपद्यते इति दोषः न अत्र लगति। एवं स्थिते शब्दे ऋडर्थः नोपपद्यते इत्याक्षेपे समाहितेऽपि शब्दे व्याकरणे प्रोक्ताद्यर्थे तद्धिताः नोपपद्यन्ते इति दोषः न वारितः। अतः पक्षान्तरम् आश्रित्य समाहितम्। एवं तर्हि नाम यद्यपि एकस्तु दोषः वारितः अन्यः दोषः अस्ति। कस्मिन् पक्षे व्याकरणं नाम शब्दः इत्युक्ते एवं तर्हि लक्ष्यलक्षणे व्याकरणं लक्ष्यञ्च लक्षणञ्च लक्ष्यलक्षणे। लक्ष्यं नाम उदाहरणं लक्षणं नाम सूत्रम् इत्युभयं मिलित्वा व्याकरणपदवाच्यं भवति। न केवलं प्रयोगः न केवलं सूत्रम् उभयं मिलित्वा व्याकरणपदवाच्यं भवति इति। अत्र पुनः दोषः शङ्कितः। भोः इदानीमपि पुनः दोषः। भवता किमुक्तं लक्ष्यं लक्षणम् इति समुदायः यत्र वर्तते अस्य समुदायस्य व्याकरणम् इति व्यवहारश्चेत् दोषः। कः दोषः? समुदाये प्रयुक्तः व्याकरणशब्दः अवयवे नोपपद्यते। सूत्राणि च अधीयानः इष्यते वैयाकरणः इति। लोके वैयाकरणः इति शब्दः प्रयुज्यते। व्याकरणम् अधीते इति वैयाकरणः। नाम तदधीते तद्वेद। व्याकरणशब्दात् अधीते इत्यर्थे वा वेद इत्यर्थे वा अण्प्रत्यये कृते सति वैयाकरणे शब्दः निष्पद्यते। नाम वृद्धिरादैच अदेङ्गुणः इकोणोर्धि इत्यादीनि सूत्राणि धीयानः यः पुरुषः भवति स वैयाकरणः इत्युच्यते। स तु प्रयोगान् नाम लक्ष्याणि नाधीते केवलं सूत्राणि एव अधीते। तस्यापि वैयाकरणः इति व्यवहारः वर्तते। भौदुक्तरीत्या तु यस्तु पुरुषः लक्ष्याणि लक्षणानि च इत्येतदुभयमधीते स एव वैयाकरणः इति वक्तुं शक्येत। अतः समुदाये प्रयुक्तः व्याकरणशब्दः अवयवे कथं वा उपपद्यते इति पुनः अत्र आक्षेपः आगतः। नैष दोषः। भोः समुदाये प्रयुक्ताः अपि शब्दाः अवयवेषु अपि वर्तन्ते। तद्यथा पूर्वे पञ्चालाः उत्तरे पञ्चालाः तैलं भुक्तं घृतं भुक्तं शुक्लः नीलः कृष्णः इति। नाम अत्र उदाहरणार्थं तैलं भुक्तं घृतं भुक्तम् इति स्वीकुर्मः। स्पष्टं ज्ञायते। तैलमित्युक्ते तिलानां विकारः इत्युक्ते तैलं भुक्तम् इत्युक्ते तिलानां यावान् विकारः वर्तते स सर्वोऽपि अनेन न भुक्तः। किन्तु तैले कश्चन अंशः भुक्तः तावता अपि तैलं भुक्तम् इति व्यवहारः अस्ति। एवं घृतम् इत्युक्ते किञ्चित् बृहत् प्रमाणकं घृतं कुत्रचित् वर्तते पात्रविशेषे। तस्मिन् पात्रे विद्यमानं सर्वं घृतम् अनेन न भुक्तं किञ्चिदेव तदा भुक्तं किन्तु घृतं भुक्तम् इति व्यवहारः अस्ति। अनेन किं ज्ञायते? समुदाये प्रयुज्यमानः
शब्दः अवयवेऽपि प्रयोक्तुं शक्यते इति हेतोः नायं दोषः अथवा पुनरस्तु सूत्रम्। एतावत्पर्यन्तं किं जातमित्युक्ते व्याकरणं नाम सूत्रम् इत्युक्ते दोषः उक्तः। व्याकरणं नाम शब्दः इत्युक्ते दोषः उक्तः, केचन दोषाः वारिताः, एकस्तु दोषः अवशिष्टः। तदनन्तरं तृतीयः पक्षः व्याकरणं नाम लक्षलक्षणे व्याकरणम् इत्युक्तं। लक्षलक्षणे व्याकरणम् इत्यत्र कोऽपि संशयः नास्ति, स तु सिद्धान्त एव। किं नाम व्याकरणम् इत्युक्ते लक्षलक्षणे व्याकरणम्। अत्र यद्यपि एकः संशयः आगतः, स तु संशयः वारितः। समुदाये प्रयुज्यमानः शब्दः अवयवे प्रयोक्तुं शक्यते इति। सम्प्रति पुनः व्याकरणनाम सूत्रम् इत्युक्ते यो दोषः प्रदर्शितः प्राक्, स दोषः इदानीं वार्यते। अथवा पुनरस्तु सूत्रम्। ननु चोक्तं सूत्रे व्याकरणे षष्ठ्यर्थो अनुपपन्नः इति। नैव दोषः व्यपदेशवद्भावेन भविष्यति इति। नाम व्यपदेशवद्भावो नाम यथा राहोः शिरः। राहुः इत्युक्ते नवसु ग्रहेषु, आदित्यादिषु नवसु ग्रहेषु कश्चन ग्रहविशेषः राहुः। राहोः शिरः एव भवति, अन्ये अवयवाः नैव भवन्ति। अथापि तत्र भेदनिमित्तिका षष्ठी तत्र प्रवर्तते, राहोः शिरः इति। तद्रीत्या प्रकृतेऽपि अतः व्यपदेशवद्भावेन षष्ठ्यर्थः अत्र उपपादयितुं शक्यते एव। इत्थं लक्षलक्षणे व्याकरणम् इति व्यवस्थाप्य सूत्रमपि व्याकरणम् इति सिद्धान्तः अभ्युपगतः। यथा इतः पूर्वतने पाठे किं शब्दस्य ज्ञाने धर्मोतप्रयोगे इत्युक्ते आदौ नाम साधुशब्दज्ञानपूर्वके प्रयोगे एव धर्मः इति पक्षं व्यवस्थाप्य अनन्तरं शब्दस्य ज्ञाने धर्मः इत्येव पक्षः अङ्गीकृतः। तद्वदत्रापि लक्षलक्षणे व्याकरणम् इति सिद्धान्तम् अङ्गीकृत्य पुनः अत्र व्याकरणं नाम सूत्रम् इत्यपि वक्तुं शक्यते। इत्येवं रीत्या व्यपदेशोद्भावेन पूर्वमागतः दोषः वार्यते इति हेतोः व्याकरणं नाम उभयथा वक्तुं शक्यते। लक्षलक्षणे व्याकरणम् अथवा सूत्रं व्याकरणम् इति। सूत्रे व्याकरणे षष्ठ्यर्थो अनुपपन्यः इत्याख्ये दोषे वारितेऽपि अन्यः दोषः अस्ति। न हि सूत्रतः एव शब्दान् प्रतिपद्यन्ते व्याख्यानतश्च उदाहरणं प्रत्युदाहरणं वाक्याध्याहारः इत्येतत् समुचितं व्याख्यानं भवति इति दोषः वारणीयः। सत्यं भोः सोऽपि दोषः वार्यते। कथमित्युक्ते अभिजानतः एतदेवं भवति, नाम सूत्रमन्यत् व्याख्यानमन्यत् न, सूत्रतः एव हि शब्दान् प्रतिपद्यन्ते। आतश्च सूत्रत एव यो ह्युत्सूत्रं कथयेत् नादो गृह्येत। अत्र आतश्च सूत्रतः एव, आतः इति कश्चन निपातः, अतश्च हेतोः इत्यर्थः। अतः व्याख्यानतश्च इत्युक्ते व्याख्यानमित्युक्ते किं व्याख्यानमिति आकाशात् नैव आगतं। सूत्रं यद्वर्तते तस्मादेव व्याख्यानं लभ्यते, न तु सूत्रापेक्षया इतर अतएव त्वम् अविजानतः एतदेवं भवति, सूत्रत एव शब्दान् प्रतिपद्यन्ते इति। उदाहरणादिकं सूत्रापेक्षया पृथक् इति मन्दबुद्धेराशयः। सर्वमिदं सूत्रादेव लभ्यते, अतः सूत्रादेव शब्दान् जानन्ति। उत्सृष्टाक्षरः नाम इष्टिः, उपसङ्ख्यानं, वक्तव्यम् इत्यादि नैरपेक्षेण सर्वोऽप्यर्थः सूत्रादेव सिद्ध्यति। अतः उक्तं प्राचीनैः सूत्रेष्वेव हि तत्सर्वं यद्वृत्तौ यच्च वार्तिके इति। वार्तिकादिभिः सूत्रार्थप्रकाशनादेव उत्सूत्रमित्युक्ते अतिक्रान्तसूत्रम् उपेक्षते, त्यज्यते।
इति शब्दकौस्तुभे प्रतिपादितम्। अत एव काशिकावृत्तेः व्याख्यानं न्यासः इति। न्यासकारः किं करोति इत्युक्ते प्रायः सर्वत्रापि यद्यत् वार्तिकं वर्तते सर्वं वार्तिकं निराकृत्य सूत्रादेव अयमर्थो लभ्यते इति हेतोः वक्तव्यम् उपसंख्यानम् इत्यादीना नाम सूत्रादेव अयमर्थो लभ्यते इति वक्तव्यम् सूत्रादेव अयमर्थो लभ्यते इति उपसंख्यानम् इत्येवं रीत्या सर्वं सूत्रादेव लभ्यते इति बहुत्र न्यासकारः साधयति। अतः एतावता अधीतस्य पाठस्य अयं सारः भवति। व्याकरणशब्दस्य कः अर्थः नाम किं नाम व्याकरणम् इति जिज्ञासा कृता। सूत्रं व्याकरणम् इति समाहितं। सूत्रं व्याकरणमित्युक्ते दोषद्वयं प्रदर्शितम्। अतः शब्दः व्याकरणम् इति पक्षः स्वीकृतः। अत्रापि केचन दोषाः शङ्किताः। अतः तं पक्षं परित्यज्य लक्षलक्षणे व्याकरणम् इति तृतीयः पक्षः स्वीकृतः। अत्र एकः दोषः प्राप्तः सोऽपि वारितः। ततः सूत्रं व्याकरणमित्युक्ते यद्दोषद्वयं प्राप्तं तदपि वारितम्। एतावता अन्ते किं जातमित्युक्ते व्याकरणपदार्थः कः इत्युक्ते लक्षलक्षणे व्याकरणम् अथवा सूत्रं व्याकरणम् इति सिद्धान्तद्वयमपि भाष्यकाराणां सम्मतम् इति सिद्धम् इति शम्।